एकश्लोकी मल्हारी महात्म्य अक्राव पूर्वं धर्मसूतास्तपोवनकथा जिष्णुं विष्णुं अतिथम् भजन तेनावतिरक्षितो तत्रोल्कामुखमुख्य दैत्य निवहं हत्वा मनिमल्लकं देव प्रेम

भूतास्ता पोवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुम् अतीत्य शम्भुम् भजनते नावतिर्यक्षितो तत्रोल्कामुखमुख्य दैत्य निवहम् हत्वा मुनिमल्लकम् देव प्रेम पुरेर्थितो वतु वसनलिङ्गम् द्वयात्मार्थध पूर्वम् मल्ले जिष्णुं विष्णुं अतिथ्यशम्भुं भजन तेनावतिर्यक्षितो तत्रोल्कामुखमुख्य दैत्य निवहं हत्वा मणिमल्लकं देवप्रेम पुरेवतु वसनलिङ्गं द्वयात्मार्थधा पूर्वं धर्मसूतास्तपोवनकता मल्लेन सन्तर्जिता जिष्णुं विष्णुम् शम्भुम् भजनते नावतिर्यक्षितो। तत्रोल्कामुखमुख्य दैत्य निवहं हत्वा मनिमल्लकं देवः प्रेम पुरेवतु वसनलिङ्गं द्वयात्मार्थधा पूर्वं धर्मसूतास्तपोवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं मतित्यशम्भुं भावतिर्यक्षितो तत्रोल्ख्य देत्य निवहं हत्वा पुरेर्थितो वतु। वसनलिङ्गं द्वयात्मार्थध पूर्वं धर्मसूतास्तपोवनकथामल्लेन सन्तर्जिता जिष्णुं विष्णुं तत्रोल्कामुखमुख्य दैत्य निवाहं हत्वा मनिमल्लकम् देवः पुरे वसनलिङ्गं द्वयात्मार्थधा पूर्वं धर्मसूतास्तपोवनगता मल्लेन सन्तर्जिता जिष्णुम् विष्णुम् अतित्यशम्भुं भजन तत्रोल्कामुखमुख्य दैत्य निवहं हत्वा मनिमल्लकं देवप्रेम पुरे वसनलिङ्गं द्वयात्मार्थधा पूर्वं धर्मसूतास्तपोवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं अतिथ्यशम्भुं भजन तेनावतिर्यक्षितो तत्रोल्कामुखमुख्य दैत्य निवहं हत्वा मनिमल्लकं देव प्रेम पुरेवतु वसनलिङ्गं द्वयात्मार्थधा पूर्वं धर्मसूतास्तपोवनगता मल्लेन सन्तर्जिता जिष्णुं विष्णुं अतिथ्यशम्भुं भजन तेनावतिर्यक्षितो तत्रोल्कामुखमुख्य दैत्य हत्वा मणिमल्लकम् देवः प्रेम पुरेऽर्थितोऽवतु वसनलिङ्गं द्वयात्मार्थ पूर्वं धर्मसूतास्तपोवनकथा जिष्णुं विष्णुं अतित्यशम्भुं भजन तेनावतिर्यक्षितो तत्रोल्कामुखमुख्य दैत्य निवहं हत्वा मनिमल्लकं देवः प्रेम पुरेवतु वसनलिङ्गं द्वयात्मार्थधा